विष्णुब्रह्मादिदेवैः क्षितिभरहरणे प्रार्थितः प्रादुरासी दैवक्यां नन्दनन्दी शिशुवधविहितां पूतनां यो जघान उत्थानोत्सुक्यकाले रथचरणगतं चासुरं पादघातैः चक्रावर्तं च मात्रा गुरुरिति निहितो भूतले सोऽवतान्माम् दध्नो मत्रस्य भङ्गाद्युपगमितरुषा नन्दपत्न्याथ बद्धः कृच्छ्रेणो लूखलेयो धनपतितनयौ मोचयामास शापात् नन्दाद्यैः प्राप्य वृन्दावनमिह रमयन् वेणुनादादिभिर्यो वत्सान् पान्वत्सरूपं क्रतुभुगरिमथो पोथयन् सोऽवतान्माम् रक्षन् वत्सान् वयस्यैः बकमभिनदथो तिग्मतुण्डे गृहीत्वा प्रीतिं कर्तुं सखीनां खरमपि बलतो घातयन् कालियाहिम् उन्मथ्योद्वास्य कृष्णामतिविमलजलां यो व्यदाद्धाववह्निं सुप्तानावृत्य गोष्ठे स्थितमपि बदसौ दुष्टवृक्षच्छिदव्यात् दुर्गारण्यप्रवेशाच्युतनिजसरणीन् गोगणानाह्वयद्यो दावाग्निं तत्र पीत्वा समपुषदनुगान् गोपकानाविषण्णान् गोभिर्गोपैपरीतः सरिदुदकतटस्थूफले भोज्यमन्नं भुक्त्वा वेणोर्निनादाद्व्रजगतवनिता चित्तहारी समाव्यात् कृष्णोऽस्माकं पतिः स्यादिति कृततपसां मज्जने गोपिकानां नग्नानां वस्त्रदाता द्विजवरवनिता नीतमन्नं समश्नन् श्रान्तैर्गोपैः समं यो बलमथनबलावाहृतेऽस्मिन् सवृष्टौ प्रोद्धृत्याहार्यवर्यं निजजनमखिलं पालयन् पात्वसौ माम् गोविन्दाख्योऽथ तातं जलपतिहृतमानीय लोकं स्वकीयं नन्दादीनां प्रदर्श्या व्रजगतवनिता गानकृष्टार्थचित्ताः यः कालिन्द्यां निशायाम् अरमयदमलज्योत्स्नया दीपतायां चार्वङ्गीर्नर्मवाक्यैः स्तनभरनमिता प्रीणयन् प्रीयतां नः अन्तर्धत्ते स्म तासां मदहरणकृते त्वेकया क्रीडमानः स्वस्कन्धारोपणाद्यैः पुनरपि पिहितो गर्वशान्त्यै मृगाक्ष्याः खिन्नानां गोपिकानां बहुविधनुतिभिर्यो वहन् प्रीतिमाविः प्राप्तो रासोत्सवेनान्यरमयदबलाः प्रीयतां मे हरिः सः हत्वा यः शङ्खचूडं मणिमथसमदादग्रजायार्तगोपी गीतानेकस्वलीलो हृतवृषभमः पूर्वदेवो मरेढ्यः केशिप्राणापहारी सुरमुनिवदनप्रार्थिता शेषकृत्यो हत्वा पुत्रं मयस्य स्वजनमपि हितं मोचयन्मोक्षदस्य अक्रूराकारितो यान् व्रजयुवतिजनान् सान्तयित्वाभितप्तान् स्वं रूपं मज्जते स्मै विलसितमहिगं दर्शयंस्तेन वन्द्यः यो गत्वा कंसधानीं हृतरजकशिराश्चारुवेशः सुधाम्नः प्रीतिं कुर्वं स्त्रिवक्त्रां व्यतनुतरुचिरां पौरमह्योऽवतात्सः शार्वं भङ्क्त्वा धनुर्यो बलमपि धनुषो रक्षकं कुञ्जरं तं मल्लांश्चाणूरपूर्वानपि सहसहजो मर्दयंस्तुङ्गमञ्चात् भोजेशं पातयित्वा व्यसुमकृतनिजानन्दयन् प्राप्य गर्गात् द्वैजं संस्कारमाप्तो गुरुमथ विदिता शेषविद्योऽवतान्नः
दत्त्वा पुत्रं प्रवक्त्रे प्रतिगतमधुरः सान्त्वयन्नुद्धवा स्यात् गोष्ठस्थानन्दपूर्वान् अरमयदबलां प्रीतिकृत्यः शुभस्य अक्रूरस्याथ तेन प्रतिविदितपृथा पुत्रकृत्यो जरायाः सूनुं निर्भिन्नसेनं व्यतनुत बहुशो विद्रुतं नः सपायात् पुर्या निर्गत्य रामादथ सह मुसली प्राप्य कृष्णोऽभ्यनुज्ञाम् गोमन्तं चापि मौलिं खगपतिविहितं वासुदेवं शृगालम् हत्वा शत्रुं च पुर्यामधिजलधिपुरीं निर्मितां बन्धुवर्गान् निन्येयः सोवतान्नः प्रमथिथ यवनो मौचुकुन्दाक्षिवह्नेः राज्ञा संस्तूयमानो हतयवनबलो भीतवन्मागधेशात् गोमन्तं प्राप्य भूयो जितमघदपतिर्जातशान्ताग्निशैलः आगत्य द्वारकाम्यो हृदिकसुतगिरा ज्ञातकौन्तेयकृत्यः पश्यत्स्वादाय भैष्मीं नृषु युधि जितवान् भूभृतप्रीयतां नः वैरोप्यं रुक्मिणीयो कृतमणिसहितां जाम्बवद्देहजातां सत्यां तेनैव युक्तामपि परिजगृहे हस्तिनं कुल्यहेतोः यातो व्यस्याथ सत्या शुचमथ समगाद्वारकां सत्ययेतो द्रष्टुं पार्थान् सकृष्णान् द्रुपदपुरमगाद्विद्धलक्ष्यान् सपायात् कृष्णः प्राप्याथ सत्राजितहितवधकृत् यश्वफल्कस्य सूनौ रत्नं सन्दर्श्य रामं व्यधितगतरुषं द्रष्टुकामप्रतस्थे इन्द्रप्रस्थस्थपार्थान् अथ सह विजयो यामुनं तीरमायन् कालिन्दीं तत्र लब्ध्वा यमसुतपुरकृत् पातु मां द्वारकास्थः यो जह्रे मित्रविन्दामथ दृढवृषभान् सप्तबद्ध्वाथ नीलां भद्रां मद्रेशकन्यामपि परिजगृहे शक्रविज्ञापितार्थः तार्क्ष्यारूढः स भार्यो हिमगिरिशिखरे भौमदुर्गं समेत्य छित्त्वा दुर्गानि कृत्वा मुरगलमरिणा देवतेड्यः समाव्यात् 35 सचिववरसुतान् भूमिजेनातिघोरम् युद्धं कृत्वा गजाद्यैररिहृतशिरसं तं व्यदाद्भूस्तुतोऽथा कृत्वा राज्येस्य सूनुं वरयुवतिजनान् भूरिशश्चारुवेशान् प्रापय्यद्वारकां सोऽकृतमुदमदितेः कुण्डलाभ्यामवेन्मा इन्द्राराध्योऽमरेन्द्रप्रियतममगमाहृत्य देवान् विजित्य प्राप्याथ द्वारकां सुतमतिरुचिरं रुक्मिणीतप्रपेदे भ्रातृव्यं पौण्ड्रकाख्यं पुररुधमतनोत्कृष्टशीर्षं तदीया पत्योत्पन्नां च कृत्यां रथचरणरुचा कालयन् कामधुक्स्यात् कृष्णः सूर्योपरागे निजयुवतिगणैर्भार्गवं क्षेत्रमाप्तः तत्रायातान् स्वबन्धून् मुनिगणमपि सन्तोष्य यज्ञं स्वपित्रा योऽनुष्ठाप्याप्यनैजं पुरमथ वदितानेकतत्त्वानि पित्रे
मातुः पुत्रान् प्रदर्श्याकृतहितमहितं मेपनुद्यात् स ईशः रुक्मिण्या नर्मवाक्यैररमत बहुभिः स्त्रीजनैर्योथ पुत्रान् एकैकस्यां प्रपेदे दश दश रुचिरान् पौत्रकानप्यनेकान् पौत्रस्योद्वाहकाले भृशकुपितबलात् रुक्मिणीं घ्रातयित्वा नन्दन् योषिद्घणेन प्रतिगृहमबला प्रीतिकारी गतिर्मे नानारत्नप्रदीप्ता समविभवयुत द्वैष्टसाहस्रकान्ता गेहेष्वश्नन् शयानः क्व च जपमृगयादीनि कुर्वन् क्वचिच्च दीव्यन्नक्षैर्ब्रुवाणः प्रवचनमपरैर्मन्त्रयन्नेवमादी व्यापारान्नारदस्य प्रतिसदनमहो दर्शयन्नः सपायात् प्रातर्ध्यायन् प्रसन्नः कृतनिजविहित सत्सभां प्राप्य कृष्णो दूतं राज्ञां प्रतोष्यामरमुनिविदिता शेषकृत्यप्रयातः शक्रप्रस्थं च मोभिर्बहुविभवयुतं बन्धुभिर्मानितोऽयं भीमेनापात्यबार्हद्रथमथ नृपतीन् मोचयन्मे प्रसीदेत् पुत्रं राज्येस्य कृत्वा हृतशिरसमथो चेदिराजं विधाय प्रोद्यन्तं राजसूयं यमसुतविहितं संस्थितं यो विधाय शक्रप्रस्तात् प्रयातो निजनगरमसौ साल्वभग्नं समीक्ष्य क्रुद्धोऽग्नन् अब्धिगं तं शिववरबलिनं यान्पुरं पातु नित्यम् विप्रादाकर्ण्यधर्मं वनगतमनुजैः सान्त्वयित्वैत्य सर्वान् अभ्येत्य द्वारकां यो नृगमथ कुजनीं दिव्यरूपं चकार गत्वा वै देहगेहं कतिपयदिवसांस्तत्र नीत्वातिभक्तौ सन्तोष्य द्वारकां यान् बहुबलसमितो यन्नुपप्लाव्यमव्यात् दौत्यं कुर्वन्ननन्ता निजरुचिरतनूर्दर्शयन् दिव्यदृष्टेः गीतातत्त्वोपदेशाद्रणमुखविजयस्याचरन् सारथित्वम् नीत्वा कैलासमेनं पशुपतिमुखतो दापयित्वास्त्रमस्मै भीमेनापात्यदुष्टं क्षितिपतिमकरोद्धर्मराजं तमीडे प्राप्तस्थानं यदूनां प्रियसखमकृतावाप्तकामं कुचेलं कुर्वन् कर्माश्वमेधं निजभवनमथो दर्शयित्वार्जुनाय पुत्रान् विप्राय दत्त्वा सहसहजमसौ दन्तवक्त्रं निपात्य प्राप्याथ द्वारकां स्वां समवतु विहरन् उद्धवायोक्ततत्त्वः रक्षन् लोकान् समस्तान् निजजननयनानन्दकारी निरस्ता वद्यः सौख्यैकमूर्तिः सुरतरुकुसुमैः कीर्यमाणोऽमरेन्द्रैः सिद्धैर्गन्धर्वपूर्वैर्जय जय वचनैः स्तूयमानोऽत्र कृष्णः स्त्रीभिः पुत्रैश्च पौत्रैः स जयति भगवान् सर्वसम्पत्समृद्धः इति श्रीकृष्णचारित्रमञ्जरीलेशतः कृतः राघवेन्द्रेण यतिना भूयात् कृष्णप्रसादतः। श्रीकृष्णार्पणमस्तु।